अथ चन्द्रग्रहणपीडापरिहारकम् अष्टदिक्पालस्तोत्रम्। योऽसौ वज्रधरो देव आदित्यानाम् प्रभुर्मतः सहस्रनयनः शक्रो ग्रहपीडाम् व्यपोहतु। मुखं यः सर्वदेवानाम् सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूतामग्निः पीडाम् व्यपोहतु। यः कर्मसाक्षी जगताम् धर्मो महिषवाहनः यमश्चन्द्रोपरागोत्थाम् ग्रहपीडाम् व्यपोहतु। रक्षो गणाधिपः साक्षी नीलाञ्जनसमप्रभः खड्गहस्तो निर्ऋतिश्च ग्रहपीडाम् व्यपोहतु। नागपाशधरो देवः सदा मकरवाहनः सजलाधिपतिर्देवो ग्रहपीडाम् व्यपोहतु। प्राणरूपो हि लोकानाम् साक्षात् कृष्णमृगप्रियः वायुश्चन्द्रोपरागोत्थाम् ग्रहपीडाम् व्यपोहतु। योऽसौ निधिपतिर्देवः खड्गशूलगदाधरः चन्द्रोपरागकलुषम् धनदो मे व्यपोहतु। योऽसाविन्दुधरो देवः पिनाकी वृषवाहनः चन्द्रोपरागपापानि सनाशयतु शङ्करः। त्रैलोक्ये यानि भूतानि स्थावराणि चराणि च ब्रह्मविष्ण्वर्करुद्राश्च दहन्तु मम पातकम्।